श्रीमहाकाल अष्टोत्तरशतनामावलिः। ॐ श्री शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कवर्दिने नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ महाकालाय नमः। ॐ कालाय नमः। ॐ कालभैरवाय नमः। ॐ पशुपतये नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ रुद्राय नमः। ॐ सर्वाय नमः। ॐ हराय नमः। ॐ शूलपाणये नमः। ॐ गिरिशाय नमः। ॐ गिरिजापतये नमः। ॐ मृत्युञ्जयाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ दिगम्बराय नमः। ॐ योगीश्वराय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ भवाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्धकासुरनिषूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ अजाय नमः। ॐ अव्ययाय नमः। ॐ दयालवे नमः। ॐ करुणाकराय नमः। ॐ कपालिने नमः। ॐ भस्मप्रियाय नमः। ॐ नागभूषणाय नमः। ॐ कालरुद्राय नमः। ॐ कालीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ अनादाय नमः। ॐ अनन्ताय नमः। ॐ महायोगिने नमः। ॐ सिद्धेश्वराय नमः। ॐ महाबलाय नमः। ॐ कालदण्डधराय नमः। ॐ भैरवाय नमः। ॐ शमशानवासिने नमः। ॐ शमशानपदये नमः। ॐ वैराग्यनिधये नमः। ॐ तपस्विने नमः। ॐ भूतनाथाय नमः। ॐ गणाधिपाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धरसाय नमः। ॐ महावीराय नमः। ॐ कालरूपाय नमः। ॐ कालभक्षकाय नमः। ॐ सर्वभक्षकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ कालातीताय नमः। ॐ योगधारणाय नमः। ॐ त्रिकालज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वदाय नमः। ॐ सर्वरक्षकाय नमः। ॐ अविनाशिने नमः। ॐ विश्वनाथाय नमः। ॐ लोकनाथाय नमः। ॐ महात्मने नमः। ॐ मुक्तिदाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ कृपाणवे नमः। ॐ भक्तवत्सलाय नमः। ॐ भोलानाथाय नमः। ॐ आशुतोषाय नमः। ॐ शिवप्रियाय नमः। ॐ नटराजाय नमः। ॐ ताण्डवप्रियाय नमः। ॐ कैलासवासिने नमः। ॐ कैलासनाथाय नमः। ॐ व्योमकेशाय नमः। ॐ रुद्ररूपाय नमः। ॐ कालाग्निरुद्राय नमः। ॐ महातेजसे नमः। ॐ लोककर्त्रे नमः। ॐ लोकपालकाय नमः। ॐ लोकसंहारकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ शुद्धाय नमः। ॐ बुद्धाय नमः। ॐ नित्याय नमः। ॐ निराकाराय नमः। ॐ निर्गुणाय नमः। ॐ निर्विकाराय नमः। ॐ निरञ्जनाय नमः। ॐ सर्वव्यापिने नमः। ॐ अनन्तशक्तये नमः। ॐ परमात्मने नमः। ॐ महाकालेश्वराय नमः। ॐ श्री महाकालाय नमः। ॐ श्री शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कवर्दिने नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ महाकालाय नमः। ॐ कालाय नमः। ॐ कालभैरवाय नमः। ॐ पशुपतये नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ रुद्राय नमः। ॐ सर्वाय नमः। ॐ हराय नमः। ॐ शूलपाणये नमः। ॐ गिरिशाय नमः। ॐ गिरिजापतये नमः। ॐ मृत्युञ्जयाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ दिगम्बराय नमः। ॐ योगीश्वराय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ भवाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्धकासुरनिषूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ अजाय नमः। ॐ अव्ययाय नमः। ॐ दयालवे नमः। ॐ करुणाकराय नमः। ॐ कपालिने नमः। ॐ भस्मप्रियाय नमः। ॐ नागभूषणाय नमः। ॐ कालरुद्राय नमः। ॐ कालेश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ अनादाय नमः। ॐ अनन्ताय नमः। ॐ महायोगिने नमः। ॐ सिद्धेश्वराय नमः। ॐ महाबलाय नमः। ॐ कालदण्डधराय नमः। ॐ भैरवाय नमः। ॐ शमशानवासिने नमः। ॐ शमशानपदये नमः। ॐ वैराग्यनिधये नमः। ॐ तपस्विने नमः। ॐ भूतनाथाय नमः। ॐ गणाधिपाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धरसाय नमः। ॐ महावीराय नमः। ॐ कालरूपाय नमः। ॐ कालभक्षकाय नमः। ॐ सर्वभक्षकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ कालातीताय नमः। ॐ योगधारणाय नमः। ॐ त्रिकालज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वदाय नमः। ॐ सर्वरक्षकाय नमः। ॐ अविनाशिने नमः। ॐ विश्वनाथाय नमः। ॐ लोकनाथाय नमः। ॐ महात्मने नमः। ॐ मुक्तिदाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ कृपाणवे नमः। ॐ भक्तवत्सलाय नमः। ॐ भोलानाथाय नमः। ॐ आशुतोषाय नमः। ॐ शिवप्रियाय नमः। ॐ नटराजाय नमः। ॐ ताण्डवप्रियाय नमः। ॐ कैलासवासिने नमः। ॐ कैलासनाथाय नमः। ॐ व्योमकेशाय नमः। ॐ रुद्ररूपाय नमः। ॐ कालाग्निरुद्राय नमः। ॐ महातेजसे नमः। ॐ लोककर्त्रे नमः। ॐ लोकपालकाय नमः। ॐ लोकसंहारकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ शुद्धाय नमः। ॐ बुद्धाय नमः। ॐ नित्याय नमः। ॐ निराकाराय नमः। ॐ निर्गुणाय नमः। ॐ निर्विकाराय नमः। ॐ निरञ्जनाय नमः। ॐ सर्वव्यापिने नमः। ॐ अनन्तशक्तये नमः। ॐ परमात्मने नमः। ॐ महाकालेश्वराय नमः। ॐ श्री महाकालाय नमः। ॐ श्री शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कवर्दिने नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ महाकालाय नमः। ॐ कालाय नमः। ॐ कालभैरवाय नमः। ॐ पशुपतये नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ रुद्राय नमः। ॐ सर्वाय नमः। ॐ हराय नमः। ॐ शूलपाणये नमः। ॐ गिरिशाय नमः। ॐ गिरिजापतये नमः। ॐ मृत्युञ्जयाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ दिगम्बराय नमः। ॐ योगीश्वराय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ भवाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्धकासुरनिषूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ अजाय नमः। ॐ अव्ययाय नमः। ॐ दयालवे नमः। ॐ करुणाकराय नमः। ॐ कपालिने नमः। ॐ भस्मप्रियाय नमः। ॐ नागभूषणाय नमः। ॐ कालरुद्राय नमः। ॐ कालीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ अनादये नमः। ॐ अनन्ताय नमः। ॐ महायोगिने नमः। ॐ सिद्धेश्वराय नमः। ॐ महाबलाय नमः। ॐ कालदण्डधराय नमः। ॐ भैरवाय नमः। ॐ शमशानवासिने नमः। ॐ शमशानपदये नमः। ॐ वैराग्यनिधये नमः। ॐ तपस्विने नमः। ॐ भूतनाथाय नमः। ॐ गणाधिपाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धरसाय नमः। ॐ महावीराय नमः। ॐ कालरूपाय नमः। ॐ कालभक्षकाय नमः। ॐ सर्वभक्षकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ कालातीताय नमः। ॐ योगधारणाय नमः। ॐ त्रिकालज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वदाय नमः। ॐ सर्वरक्षकाय नमः। ॐ अविनाशिने नमः। ॐ विश्वनाथाय नमः। ॐ लोकनाथाय नमः। ॐ महात्मने नमः। ॐ मुक्तिदाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ कृपाणवे नमः। ॐ भक्तवत्सलाय नमः। ॐ भोलानाथाय नमः। ॐ आशुतोषाय नमः। ॐ शिवप्रियाय नमः। ॐ नटराजाय नमः। ॐ ताण्डवप्रियाय नमः। ॐ कैलासवासिने नमः। ॐ कैलासनाथाय नमः। ॐ व्योमकेशाय नमः। ॐ रुद्ररूपाय नमः। ॐ कालाग्निरुद्राय नमः। ॐ महातेजसे नमः। ॐ लोककर्त्रे नमः। ॐ लोकपालकाय नमः। ॐ लोकसंहारकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ शुद्धाय नमः। ॐ बुद्धाय नमः। ॐ नित्याय नमः। ॐ निराकाराय नमः। ॐ निर्गुणाय नमः। ॐ निर्विकाराय नमः। ॐ निरञ्जनाय नमः। ॐ सर्वव्यापिने नमः। ॐ अनन्तशक्तये नमः। ॐ परमात्मने नमः। ॐ महाकालेश्वराय नमः। ॐ श्री महाकालाय नमः। ॐ श्री शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कवर्दिने नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ महाकालाय नमः। ॐ कालाय नमः। ॐ कालभैरवाय नमः। ॐ पशुपतये नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ रुद्राय नमः। ॐ सर्वाय नमः। ॐ हराय नमः। ॐ शूलपाणये नमः। ॐ गिरिशाय नमः। ॐ गिरिजापतये नमः। ॐ मृत्युञ्जयाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ दिगम्बराय नमः। ॐ योगीश्वराय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ भवाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्धकासुरनिषूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ अजाय नमः। ॐ अव्ययाय नमः। ॐ दयालवे नमः। ॐ करुणाकराय नमः। ॐ कपालिने नमः। ॐ भस्मप्रियाय नमः। ॐ नागभूषणाय नमः। ॐ कालरुद्राय नमः। ॐ कालेश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ अनादाय नमः। ॐ अनन्ताय नमः। ॐ महायोगिने नमः। ॐ सिद्धेश्वराय नमः। ॐ महाबलाय नमः। ॐ कालदण्डधराय नमः। ॐ भैरवाय नमः। ॐ शमशानवासिने नमः। ॐ शमशानपदये नमः। ॐ वैराग्यनिधये नमः। ॐ तपस्विने नमः। ॐ भूतनाथाय नमः। ॐ गणाधिपाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धरसाय नमः। ॐ महावीराय नमः। ॐ कालरूपाय नमः। ॐ कालभक्षकाय नमः। ॐ सर्वभक्षकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ कालातीताय नमः। ॐ योगधारणाय नमः। ॐ त्रिकालज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वदाय नमः। ॐ सर्वरक्षकाय नमः। ॐ अविनाशिने नमः। ॐ विश्वनाथाय नमः। ॐ लोकनाथाय नमः। ॐ महात्मने नमः। ॐ मुक्तिदाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ कृपाणवे नमः। ॐ भक्तवत्सलाय नमः। ॐ भोलानाथाय नमः। ॐ आशुतोषाय नमः। ॐ शिवप्रियाय नमः। ॐ नटराजाय नमः। ॐ ताण्डवप्रियाय नमः। ॐ कैलासवासिने नमः। ॐ कैलासनाथाय नमः। ॐ व्योमकेशाय नमः। ॐ रुद्ररूपाय नमः। ॐ कालाग्निरुद्राय नमः। ॐ महातेजसे नमः। ॐ लोककर्त्रे नमः। ॐ लोकपालकाय नमः। ॐ लोकसंहारकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ शुद्धाय नमः। ॐ बुद्धाय नमः। ॐ नित्याय नमः। ॐ निराकाराय नमः। ॐ निर्गुणाय नमः। ॐ निर्विकाराय नमः। ॐ निरञ्जनाय नमः। ॐ सर्वव्यापिने नमः। ॐ अनन्तशक्तये नमः। ॐ परमात्मने नमः। ॐ महाकालेश्वराय नमः। ॐ श्री महाकालाय नमः। ॐ श्री शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कवर्दिने नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ महाकालाय नमः। ॐ कालाय नमः। ॐ कालभैरवाय नमः। ॐ पशुपतये नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ रुद्राय नमः। ॐ सर्वाय नमः। ॐ हराय नमः। ॐ शूलपाणये नमः। ॐ गिरिशाय नमः। ॐ गिरिजापतये नमः। ॐ मृत्युञ्जयाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ दिगम्बराय नमः। ॐ योगीश्वराय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ भवाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्धकासुरनिषूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ अजाय नमः। ॐ अव्ययाय नमः। ॐ दयालवे नमः। ॐ करुणाकराय नमः। ॐ कपालिने नमः। ॐ भस्मप्रियाय नमः। ॐ नागभूषणाय नमः। ॐ कालरुद्राय नमः। ॐ कालेश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ परमेश्वराय नमः। ॐ अनादये नमः। ॐ अनन्ताय नमः। ॐ महायोगिने नमः। ॐ सिद्धेश्वराय नमः। ॐ महाबलाय नमः। ॐ कालदण्डधराय नमः। ॐ भैरवाय नमः। ॐ शमशानवासिने नमः। ॐ शमशानपदये नमः। ॐ वैराग्यनिधये नमः। ॐ तपस्विने नमः। ॐ भूतनाथाय नमः। ॐ गणाधिपाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धरसाय नमः। ॐ महावीराय नमः। ॐ कालरूपाय नमः। ॐ कालभक्षकाय नमः। ॐ सर्वभक्षकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ कालातीताय नमः। ॐ योगधारणाय नमः। ॐ त्रिकालज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वदाय नमः। ॐ सर्वरक्षकाय नमः। ॐ अविनाशिने नमः। ॐ विश्वनाथाय नमः। ॐ लोकनाथाय नमः। ॐ महात्मने नमः। ॐ मुक्तिदाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ कृपाणवे नमः। ॐ भक्तवत्सलाय नमः। ॐ भोलानाथाय नमः। ॐ आशुतोषाय नमः। ॐ शिवप्रियाय नमः। ॐ नटराजाय नमः। ॐ ताण्डवप्रियाय नमः। ॐ कैलासवासिने नमः। ॐ कैलासनाथाय नमः। ॐ व्योमकेशाय नमः। ॐ रुद्ररूपाय नमः। ॐ कालाग्निरुद्राय नमः। ॐ महातेजसे नमः। ॐ लोककर्त्रे नमः। ॐ लोकपालकाय नमः। ॐ लोकसंहारकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ शुद्धाय नमः। ॐ बुद्धाय नमः। ॐ नित्याय नमः। ॐ निराकाराय नमः। ॐ निर्गुणाय नमः। ॐ निर्विकाराय नमः। ॐ निरञ्जनाय नमः। ॐ सर्वव्यापिने नमः। ॐ अनन्तशक्तये नमः। ॐ परमात्मने नमः। ॐ महाकालेश्वराय नमः। ॐ श्रीमहाकालाय नमः। ॐ इति श्रीमहाकाल अष्टोत्तरशतनामावलिः सम्पूर्णम्।